अथातस्नेहाध्यायं व्याख्यास्यामः इति हस्माः भगवानात्रेयः साङ्ख्यैः सङ्ख्यातसङ्ख्येयैः सहासीनं पुनर्वसुं जगद्धितार्थं पप्रच्छ वह्निवेशस्व संशयम्। किं योनयः प्रतिस्नेहाः के च स्नेहगुणाः पृथक् कालानुपानेके कस्य कतिकाश्च विचारणाः कतिमात्राः कथं मानाः पाचकेषोपदिश्यते कश्च केभ्यो हितस्नेहः प्रकर्षः स्नेहनेचकः स्नेह्याः के केचन स्निग्धाः स्निग्धातिस्निग्धलक्षणम् किं पानात् प्रथमं पीते जीर्णे किञ्च हिताहितम् के मृदुक्रूरकोष्ठाः काः व्यापदः सिद्धयश्च काः अच्छे संशोधने चैव स्नेहे का वृत्तिरिष्यते विचारणाः केषु योज्या विधिना केन तत्प्रभो स्नेहस्यामितविज्ञानज्ञानमिच्छामि वेदितुम्। अथ तत्संशयच्छेत्ता प्रत्युवाच पुनर्वसुः स्नेहानां द्विविधा सौम्ययोनिस्थावरजङ्गमा तिलः प्रियालाभिषुकौ विभीतकश्चित्राभयैरण्डमधूकसर्षपाः कुसुम्भबिल्वारुकमूलकातश्लेनिकोचकाक्षोडकरञ्जशिग्रुपाः स्नेहाशयास्थावरसंहितास्तथा स्युर्जङ्गमा मत्स्यमृगाः सपक्षिणः तेषां दधि क्षीरघृतामिषं वसा स्नेहेषु मज्जा च तथोपदिश्यते सर्वेषां तैलजातानां तिलतैलं विशिष्यते बलार्थे स्नेहने चाग्र्यमैरण्डं तु विरेचने कटूष्णं तैलमैरण्डं वातश्लेष्महरं गुरु कषायस्वादुतिक्तैश्च योजितं पित्तहन्त्रपि सर्पिस्तैलं वसा मज्जा सर्वस्नेहोत्तमामताः येषु चैवोत्तमं सर्पिः संस्कारस्यानुवर्तनात् घृतं पित्तानिलहरं रसशुक्रौजसांहितं निर्वापणं मृदुकरं स्वरवर्णप्रसादनम् मारुतघ्नं न च श्लेष्मवर्धनं बलवर्धनम् त्वच्यमुष्णं स्थिरकरं तैलं योनिविशोधनम् विद्धभग्नाहतभ्रष्टयोनिकर्णशिरोरुजि पौरुषोपचये स्नेहे व्यायामे चेष्यते वसा बलशुक्ररसश्लेष्ममेधो मज्जविवर्धनः मज्जाविशेषतोऽस्नां च बलकृत्स्नेहने हितः सर्पिः शरदि पातव्यं वसा मज्जा च माधवे तैलं प्रावृषिनात्युष्णशीते स्नेहं पिबेन्नरः वातपित्ताधिको रात्रावुष्णे चापि पिबेन्नरः श्लेष्माधिको दिवाशीते पिबेच्चामलभास्करे अत्युष्णे वा दिवा पीतो वातपित्ताधिकेन वा मूर्च्छां पिपासामुन्मादं कामलां वा समीरयेत् शीते रात्रौ पिबन् स्नेहं नरश्लेष्माधिकोऽपि वा आनाहमरुचिं शूलं पाण्डुतां वा समृच्छति जलमुष्णं घृते पेयं यूषस्तैलेऽनुशस्यते वसामज्ञोऽस्तु मण्डः स्यात् सर्वेषु उष्णमथाम्बुवा ओदनश्च विलेपी च रसो मांसं पयोदधि यवागोः सूपशाकौ च यूषः काम्बलिकः खडः
तवस्तिलपिष्टं च मद्यं लेहास्तथैव च भक्ष्यमभ्यञ्जनं वस्तिस्तथा चोत्तरवस्तयः गण्डूषः कर्णतैलं च नस्तः कर्णाक्षितर्पणम् चतुर्विंशतिरित्येता स्नेहस्य प्रविचारणा अच्छपेयस्तु यस्नेहो न तामाहुर्विचारणाम् स्नेहस्य सभिषदृष्टः कल्पः प्राथमकल्पिकः रसैश्चोपहितस्नेहः समासव्यासयोगिभिः षड्भिस्त्रिषष्टिधा सङ्ख्याम् प्राप्नोत्येकश्च केवलः एवमेताश्चतुष्षष्टिः स्नेहानाम् प्रविचारणा वो कर्तुव्याधिपुरुषान् प्रयोज्या जानता भवेत् अहोरात्रमहः कृत्स्नमर्धाहं च प्रतीक्षते प्रधाना मध्यमा ह्रस्वा स्नेहमात्रा जरां प्रति इति तिस्रः समुद्दिष्टा मात्रा स्नेहस्य मानतः तासां प्रयोगान् वक्ष्यामि पुरुषं प्रति प्रभूतस्नेहनित्या ये क्षुत्पिपासा सहा नराः पावकश्चोत्तमबलो येषां ये चोत्तमाबले गुल्मिनः सर्पदष्टाश्च विसर्पोपहताश्च ये उन्मत्ताः कृच्छ्रमूत्राश्च गाढवर्चस एव च पिबेयुरुत्तमां मात्रां तस्याः पाने गुणान् शृणु विकारान् शमयत्येषा शीघ्रं सम्यक् प्रयोजिता दोषानुकर्षिणी मात्रा सर्वमार्गानुसारिणी बल्या पुनर्नवकरी शरीरेन्द्रियचेतसाम् अरुष्वस्फोटपिटका कण्डूपामाभिरर्दिताः पुष्ठिनश्च प्रमीढाश्च वातशोणितिकाश्च ये नातिबह्वाशिनश्चैव मृदुकोष्ठास्तथैव च पिबेयुर्मध्यमां मात्रां मध्यमाश्चापि ये बले मात्रैषा मन्दविभ्रंशा न चातिबलहारिणी सुखेन च स्नेहयति शोधनार्थे च युज्यते ये तु वृद्धाश्च बालाश्च सुकुमाराः सुखोचिताः रिक्तकोष्ठत्वमहितं येषामन्दाग्नयश्च ये ज्वरातिसारकासाश्च येषां चिरसमुत्थिताः स्नेहमात्रां पिबेयुस्ते ह्रस्वां ये चावराबले परिहारे सुखा चैषा मात्रा स्नेहन ब्रह्मणि दृश्या बल्या निराबाधा चिरं चाप्यनुवर्तते वातपित्तप्रकृतयो वातपित्तविकारिणः चक्षुः कामाः क्षताः क्षीणा वृद्धा बालास्तथा बलाः आयुः प्रकर्षकामाश्च बलवर्णस्वरार्थिनः पुष्टिकामाः प्रजाकामाः सौकुमार्यार्थिनश्च ये दीप्त्योजस्मृतिमेधाग्निबुद्धीन्द्रियबलार्थिनः पिबेयुः सर्पिरार्ताश्च दाहशस्त्रविषाग्निभिः प्रवृद्धश्लेष्ममेधस्ताश्चलस्थूलगलोदराः वातव्याधिभिराविष्टा वातप्रकृतयश्च ये बलं तनुत्वं लघुतां दृढतां स्थिरगात्रताम् स्निग्धश्लक्ष्णतनुत्वक्तां ये च काङ्क्षन्ति देहिनः कृमिकोष्ठाः क्रूरकोष्ठास्तथा नाडीभिरर्दिताः पिबेयुः शीतले काले तैलं तैलोचिताश्च ये
वातातपसहाये च रूक्षा भाराध्वकर्षिताः संशुष्करेतो रुधिरा निष्पीतकफमेधसः अस्थिसन्धिशिरास्नायुमर्मकोष्ठमहारुजः बलवान् मारुतो येषां कानि चावृत्य तिष्ठति। महच्चाग्निबलं येषां वसासाज्ञाश्च ये नराः तेषां स्नेहयितव्यानां वसापानं विधीयते। दीप्ताग्नयः क्लेशसः घस्मरास्नेहसेविनः वातार्ताः क्रूरकोष्ठाश्च स्नेह्या मज्जानमाप्नुयुः। येभ्यो हितो यो यः स्नेहः स परिकीर्तितः स्नेहनस्य प्रकर्षौ तु सप्तरात्रत्रिरात्रकौ स्वेद्याश्रोधयितव्याश्च रूक्षा वातविकारिणः व्यायाममद्यस्त्रीनित्या स्नेह्यास्युर्ये च चिन्तकाः संशोधनादृते येषां रूक्षणं सम्प्रवक्ष्यते न तेषां स्नेहनं शस्तमुत्सन्नकफमेधसाम् अभिष्यन्नाननगुदा नित्यमन्दाग्नयश्च ये तृष्णामूर्च्छापरीताश्च गर्भिण्यस्तादुशोषिणः अन्नद्विषश्छर्दयन्तो जठरामगरार्दिताः दुर्बलाश्च प्रतान्ताश्च स्नेहग्लानामदातुराः न स्नेह्या वर्तमानेषु न नस्तोऽस्ति कर्मसु स्नेहपानात् प्रजायन्ते तेषां रोगाः सुदारुणाः पुरीशं ग्रथितं रूक्षं वायुरप्रगुणो मृदुः पक्ताखरत्वं रौक्ष्यं च गात्रस्यास्निग्धलक्षणम् वातानुलोम्यं दीप्तोऽग्निर्वर्चस्निग्धमसंहतम् मार्दवं स्निग्धता चाङ्गे स्निग्धानामुपजायते पाण्डुता गौरवं जाड्यं पुरीशस्या विपक्वता तन्द्रीररुचिरुत्क्लेशस्यादतिस्निग्धलक्षणम् द्रवोष्णमनभिष्यन्ति भोज्यमन्नं प्रमाणतः नातिस्निग्धमसङ्कीर्णं श्वस्नेहं पातुमिच्छता पिबेत्संशमनं स्नेहमन्नकाले प्रकाङ्क्षितः शुद्ध्यर्थं पुनराहारे नैषे जीर्णे पिबेन्नरः विष्णोदकोपचारे स्याद्ब्रह्मचारी क्षपाशयः शकृन्मूत्रानिलोद्गारानुदीर्णांश्च न धारयेत् व्यायाममुच्चैर्वचनं क्रोधशोकौ हिमातपौ वर्जयेदप्रभातं च सेवेत शयनासनम् स्नेहं पीत्वा नरस्नेहं प्रतिभुञ्जान एव च स्नेहमिथ्योपचाराद्धिजायन्ते दारुणागदाः मृदुकोष्ठस्त्रिरात्रेण स्निह्यत्यक्षोपसेवया स्निह्यति क्रूरकोष्ठस्तु सप्तरात्रेण मानवः गुडमिक्षुरसं मस्तु क्षीरमुल्लोडितं दधि पायसं कृशरां सर्पिः काश्मर्यत्रिफलारसम् द्राक्षारसं पेलुरसं जलमुष्णमथापि वा मद्यं वा तरुणं पीत्वा मृदुकोष्ठो विरिच्यते विरेचयन्ति नैतानि क्रूरकोष्ठं कदाचन भवति क्रूरकोष्ठस्य ग्रहण्यत्युल्बणानिला उदीर्णपित्ताल्पकफा ग्रहणी मन्दमारुता मृदुकोष्ठस्य तस्मात् स सुविरेच्यो नरस्मृतः उदीर्णपित्ता ग्रहणी यस्य चाग्निबलं महत् भस्मी भवति तस्याशु स्नेहः पीतोऽग्नितेजसा
स जग्ध्वा स्नेहमात्रां तामोजः प्रक्षालयन् बली स्नेहाग्निरुत्तमां तृष्णां सोपसर्गामुदीरयेत् नालं स्नेहसमृद्धस्य शमायान्नं सुगुर्वपि स चेत्सुशीतं सलिलं नासादयति दह्यते यथैवाशीविषः कक्षमध्यगः स्वविषाग्निना अजीर्णे यदि तु स्नेहे तृष्णा स्याच्छर्दयेद्विषक् शीतोदकं पुनः पीत्वा भुक्त्वा रूक्षान्नमुल्लिखेत् न सर्पिः केवलं पित्ते पेयं सामे विशेषतः सर्वं ह्यनुरजेद्देहं हत्वा संज्ञां च मारयेत् तन्द्रासोत्वेष आनाहो ज्वरस्तम्भो विसंयता कुष्ठानि कण्डूः पाण्डुत्वं शोभार्षांस्य रुचिस्पृशा जठरं ग्रहणी दोषास्तैमित्यं वाक्यनिग्रहः शूलमामप्रदोषाश्च जायन्ते स्नेहविभ्रमात् तत्राप्युल्लेखनं शस्तं स्वेदः कालप्रतीक्षणम् प्रतिव्याधिबलं बुद्ध्वा स्रंसनमेव च तक्रादिश्च प्रयोगश्च रूक्षपानान्नसेवनम् मूत्राणां त्रिफलायाश्च स्नेहव्यापत्तिभेषजम् अकाले चाहितश्चैव मात्रया न च योजितः स्नेहो मिथ्योपचाराच्च व्यापद्येतातिसेवितः स्नेहात् प्रस्कन्दनं जन्तुस्त्रिरात्रो परतः पिबेत् स्नेहवद्रवमुष्णं च त्र्यहं भुक्त्वा रसोदनम् एकाहो परतस्तद्वद्भुक्त्वा प्रच्छर्दनं पिबेत् स्यात्वसंशोधनार्थी ये वृत्तिस्नेहे विरिक्तवत् स्नेहद्विषस्नेहनित्या मृदुकोष्ठाश्च ये नराः क्लेशासहामद्यनित्यास्तेषामिष्टा विचारणा लाभतैत्तिरमायूरहांसवाराः कौक्कुटाः गव्याजौरभ्रमात्स्याश्च रसास्युस्नेहनेहिताः यवकोलकुलत्थाश्च स्नेहाः सगुडशर्कराः दाडिमं दधिसव्योषं रससंयोगसङ्ग्रहः स्नेहयन्ति किलाः पूर्वं जग्धाः सस्नेहपाणिताः कृशराश्च बहुः स्नेहास्तिलकाम्बलिकास्तथा फाणितं शृङ्गवेरं च तैलं च सुरयासः पिबेद्रूक्षो भृतैर्मांसैर्जीर्णेष्णीयाच्च भोजनम् तैलं सुरायामण्डेन वसां मज्जानमेव वा पिबन् सफाणितं क्षीरं नरस्निह्यति वातिकः धारोष्णं स्नेहसंयुक्तं पीत्वा सशर्करं पयः नरस्निह्यति पीत्वा वासरं दध्नः सफाणितम् पाञ्चप्रसृतिकीपेया पायसोमाशमिश्रकः क्षीरसिद्धो बहुस्नेहः स्नेहयेदचिरान्नरम् सर्पिस्तैलवसा मज्जा तण्डुलप्रसृतैश्रुता पाञ्चप्रसृतिकीपेया पेया स्नेहनमिच्छता शौकरो वा रसस्निग्धः सर्पिर्लवणसंयुतः पीतो द्विर्वासरे यत्नात् स्नेहयेदचिरान्नरम् ग्राम्यानूपौदकं मांसं गुडं दधिपयस्तिलान् कुष्ठीशोथी प्रमीही च स्नेहनेन प्रयोजयेत् स्नेहैर्यथार्हं तान् सिद्धैः स्नेहयेदविकारिभिः पिप्पलीभिर्हरितक्या सिद्धैस्त्रिफलयापि वा
द्राक्षामलकयूषाभ्याम् दध्ना चाम्लेन साधयेत् व्योषगर्भम् भिषक्स्नेहम् पीत्वा स्निह्यति तम् नरः यवकोलकुलत्थानाम् रसाः क्षारः सुरादधि क्षीरसर्पिश्च तत्सिद्धम् स्नेहनीयम् धृतोत्तमम् तैलमज्जवसा सर्पिर्बदरत्रिफलारसैः योनिशुक्रप्रदोषेषु साधयित्वा प्रयोजयेत् गृह्णात्यम्बु यथा वस्त्रम् प्रस्रवत्यधिकम् यथाग्निजीर्यति स्नेहस्तथा स्रवति चाधिकः यथा वाक्लेद्यमृत्पिण्डमासिक्तम् त्वरया जलम् स्रवति स्रंसते स्नेहस्तथा त्वरितसेवितः लवणोपहिता स्नेहा स्नेहयन्त्यचिरान्नरम् तद्ध्यभिष्यन्त्यरूक्षम् च सूक्ष्ममुष्णम् व्यवायि च स्नेहमग्रे प्रयुञ्जीत ततः स्वेदमनन्तरम् स्नेहस्वेदोपपन्नस्य संशोधनमथेतरत् तत्र श्लोकः स्नेहास्नेहविधिकृत्स्नव्यापत्सिद्धिः स भेषजा यथा प्रश्नम् भगवता व्याहृतम् चान्द्रभागिना इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने स्नेहाध्यायो नाम त्रयोदशोऽध्यायः।